प्रत्यङ्गिरायै नमः। ईश्वर उवाच। ॐ ताराया स्तम्भिनी देवी मोहिनी क्षोभिनी तथा हस्तिनी भ्रामिनी रौद्री संहारण्यापि तारिणी। शक्तयो हष्टौ क्रमा देवता शत्रुपक्षी नियोजिता धारिता साधकेन्द्रेण सर्वशत्रुनिवारिणी। ॐ स्तम्भिनी स्त्रीं स्त्रीं मम शत्रुन् स्तम्भय स्तम्भय। ॐ क्षोभिनी स्त्रीं स्त्रीं मम शत्रुन् क्षोभय क्षोभय। ॐ मोहिनी स्त्रीं स्त्रीं मम शत्रुन् मोहय मोहय। ॐ जृम्भिणी स्त्रीं स्त्रीं मम शत्रुन् जृम्भय जृम्भय। ॐ भ्रामिनी स्त्रीं स्त्रीं मम शत्रुन् भ्रामय भ्रामय। ॐ रौद्री स्त्रीं स्त्रीं मम शत्रुन् सन्तापय सन्तापय। ॐ संहारिणी स्त्रीं स्त्रीं मम शत्रुन् संहारय संहारय। ॐ तारिणी स्त्रीं स्त्रीं सर्वपद्भ्य सर्वभूतेभ्यं सर्वत्र रक्ष रक्ष मां स्वाहा। या इमां धारयेद्विद्यां त्रिसन्ध्यं वापि यः पठेत् स दुःखं दूरतस्त्यक्त्वा ह्यन्याच्छत्रुन्न संशयः। रणे राजकुले दुर्गे महाभये विपत्तिषु विद्या प्रत्यङ्गिरा ह्येषा सर्वतो रक्षयेन्नरम्। अनया विद्यया रक्षां कृत्वा यस्तु पठेत्सुधी मन्त्राक्षरमपि ध्यायन् चिन्तयेत् नीलसरस्वती। अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः। ॐ ह्रीं उग्रतारायै नीलसरस्वत्यै नमः। इमं स्तवं धीयानो नित्यं धारयेन्नरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयात्। न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयात्। ॐ प्रत्यङ्गिरायै नमः। ईश्वर उवाच। ॐ ताराया स्तम्भिनी देवी मोहिनी क्षोभिनी तथा हस्तिनी भ्रामिनी रौद्री संहारण्यापि तारिणी। शक्तयो हष्टौ क्रमा देवता शत्रुपक्षी नियोजिता धारिता साधकेन्द्रेण सर्वशत्रुनिवारिणी। ॐ स्तम्भिनी स्त्रीं स्त्रीं मम शत्रुन् स्तम्भय स्तम्भय। ॐ क्षोभिनी स्त्रीं स्त्रीं मम शत्रुन् क्षोभय क्षोभय। ॐ मोहिनी स्त्रीं स्त्रीं मम शत्रुन् मोहय मोहय। ॐ जृम्भिणी स्त्रीं स्त्रीं मम शत्रुन् जृम्भय जृम्भय। ॐ भ्रामिनी स्त्रीं स्त्रीं मम शत्रुन् भ्रामय भ्रामय। ॐ रौद्री स्त्रीं स्त्रीं मम शत्रुन् सन्तापय सन्तापय। ॐ संहारिणी स्त्रीं स्त्रीं मम शत्रुन् संहारय संहारय। ॐ तारिणी स्त्रीं स्त्रीं सर्वपद्भ्य सर्वभूतेभ्यं सर्वत्र रक्ष रक्ष मां स्वाहा। या इमां धारयेद्विद्यां त्रिसन्ध्यं वापि यः पठेत् स दुःखं दूरतस्त्यक्त्वा ह्यन्याच्छत्रुन्न संशयः। रणे राजकुले दुर्गे महाभये विपत्तिषु विद्या प्रत्यङ्गिरा ह्येषा सर्वतो रक्षयेन्नरम्। अनया विद्यया रक्षां कृत्वा यस्तु पठेत्सुधी मन्त्राक्षरमपि ध्यायन् चिन्तयेत् नीलसरस्वती। अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः। ॐ ह्रीं उग्रतारायै नीलसरस्वत्यै नमः। इमं स्तवं धियानो नित्यं धारयेन्नरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयात्। न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयात्। ॐ प्रत्यङ्गिरायै नमः। ईश्वर उवाच। ॐ ताराया स्तम्भिनी देवी मोहिनी क्षोभिनी तथा हस्तिनी भ्रामिनी रौद्री संहारण्यापि तारिणी। शक्तयो हष्टौ क्रमा देवता शत्रुपक्षे नियोजिता धारिता साधकेन्द्रेण सर्वशत्रुनिवारिणी। ॐ स्तम्भिनी स्त्रीं स्त्रीं मम शत्रुन् स्तम्भय स्तम्भय। ॐ क्षोभिनी स्त्रीं स्त्रीं मम शत्रुन् क्षोभय क्षोभय। ॐ मोहिनी स्त्रीं स्त्रीं मम शत्रुन् मोहय मोहय। ॐ जृम्भिणी स्त्रीं स्त्रीं मम शत्रुन् जृम्भय जृम्भय। ॐ भ्रामिनी स्त्रीं स्त्रीं मम शत्रुन् भ्रामय भ्रामय। ॐ रौद्री स्त्रीं स्त्रीं मम शत्रुन् सन्तापय सन्तापय। ॐ संहारिणी स्त्रीं स्त्रीं मम शत्रुन् संहारय संहारय। ॐ तारिणी स्त्रीं स्त्रीं सर्वपद्भ्य सर्वभूतेभ्यं सर्वत्र रक्ष रक्ष मां स्वाहा। या इमां धारयेद्विद्यां त्रिसन्ध्यं वापि यः पठेत् स दुःखं दूरतस्त्यक्त्वा ह्यन्याच्छत्रुन्न संशयः। रणे राजकुले दुर्गे महाभये विपत्तिषु विद्या प्रत्यङ्गिरा ह्येषा सर्वतो रक्षयेन्नरम्। अनया विद्यया रक्षां कृत्वा यस्तु पठेत् सुधी मन्त्राक्षरमपि ध्यायन् चिन्तयेत् नीलसरस्वती। अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः। ॐ ह्रीं उग्रतारायै नीलसरस्वत्यै नमः। इमं स्तवं धियानो नित्यं धारयेन्नरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयात्। न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयात्। ॐ प्रत्यङ्गिरायै नमः। ईश्वर उवाच। ॐ ताराया स्तम्भिनी देवी मोहिनी क्षोभिनी तथा हस्तिनी भ्रामिनी रौद्री संहारण्यापि तारिणी। शक्तयो हष्टौ क्रमा देवता शत्रुपक्षे नियोजिता धारिता साधकेन्द्रेण सर्वशत्रुनिवारिणी। ॐ स्तम्भिनी स्त्रीं स्त्रीं मम शत्रुन् स्तम्भय स्तम्भय। ॐ क्षोभिनी स्त्रीं स्त्रीं मम शत्रुन् क्षोभय क्षोभय। ॐ मोहिनी स्त्रीं स्त्रीं मम शत्रुन् मोहय मोहय। ॐ जृम्भिणी स्त्रीं स्त्रीं मम शत्रुन् जृम्भय जृम्भय। ॐ भ्रामिनी स्त्रीं स्त्रीं मम शत्रुन् भ्रामय भ्रामय। ॐ रौद्री स्त्रीं स्त्रीं मम शत्रुन् सन्तापय सन्तापय। ॐ संहारिणी स्त्रीं स्त्रीं मम शत्रुन् संहारय संहारय। ॐ तारिणी स्त्रीं स्त्रीं सर्वपद्भ्य सर्वभूतेभ्यं सर्वत्र रक्ष रक्ष मां स्वाहा। या इमां धारयेद्विद्यां त्रिसन्ध्यं वापि यः पठेत् स दुःखं दूरतस्त्यक्त्वा ह्यन्याच्छत्रुन्न संशयः। रणे राजकुले दुर्गे महाभये विपत्तिषु विद्या प्रत्यङ्गिरा ह्येषा सर्वतो रक्षयेन्नरम्। अनया विद्यया रक्षां कृत्वा यस्तु पठेत्सुधी मन्त्राक्षरमपि ध्यायन् चिन्तयेत् नीलसरस्वती। अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः। ॐ ह्रीं उग्रतारायै नीलसरस्वत्यै नमः। इमं स्तवं धीयानो नित्यं धारयेन्नरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयात्। न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयात्। ॐ प्रत्यङ्गिरायै नमः। ईश्वर उवाच। ॐ ताराया स्तम्भिनी देवी मोहिनी क्षोभिनी तथा हस्तिनी भ्रामिनी रौद्री संहारण्यापि तारिणी। शक्तयो हष्टौ क्रमा देवता शत्रुपक्षे नियोजिता धारिता साधकेन्द्रेण सर्वशत्रुनिवारिणी। ॐ स्तम्भिनी स्त्रीं स्त्रीं मम शत्रुन् स्तम्भय स्तम्भय। ॐ क्षोभिनी स्त्रीं स्त्रीं मम शत्रुन् क्षोभय क्षोभय। ॐ मोहिनी स्त्रीं स्त्रीं मम शत्रुन् मोहय मोहय। ॐ जृम्भिणी स्त्रीं स्त्रीं मम शत्रुन् जृम्भय जृम्भय। ॐ भ्रामिनी स्त्रीं स्त्रीं मम शत्रुन् भ्रामय भ्रामय। ॐ रौद्री स्त्रीं स्त्रीं मम शत्रुन् सन्तापय सन्तापय। ॐ संहारिणी स्त्रीं स्त्रीं मम शत्रुन् संहारय संहारय। ॐ तारिणी स्त्रीं स्त्रीं सर्वपद्भ्य सर्वभूतेभ्यं सर्वत्र रक्ष रक्ष मां स्वाहा। या इमां धारयेद्विद्यां त्रिसन्ध्यं वापि यः पठेत् स दुःखं दूरतस्त्यक्त्वा ह्यन्याच्छत्रुन्न संशयः। रणे राजकुले दुर्गे महाभये विपत्तिषु विद्या प्रत्यङ्गिरा ह्येषा सर्वतो रक्षयेन्नरम्। अनया विद्यया रक्षां कृत्वा यस्तु पठेत्सुधी मन्त्राक्षरमपि ध्यायन् चिन्तयेत् नीलसरस्वती। अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः। ॐ ह्रीं उग्रतारायै नीलसरस्वत्यै नमः। इमं स्तवं धीयानो नित्यं धारयेन्नरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयात्। न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयात्। ॐ प्रत्यङ्गिरायै नमः। ईश्वर उवाच। ॐ ताराया स्तम्भिनी देवी मोहिनी क्षोभिनी तथा हस्तिनी भ्रामिनी रौद्री संहारण्यापि तारिणी। शक्तयो हष्टौ क्रमा देवता शत्रुपक्षे नियोजिता धारिता साधकेन्द्रेण सर्वशत्रुनिवारिणी। ॐ स्तम्भिनी स्त्रीं स्त्रीं मम शत्रुन् स्तम्भय स्तम्भय। ॐ क्षोभिनी स्त्रीं स्त्रीं मम शत्रुन् क्षोभय क्षोभय। ॐ मोहिनी स्त्रीं स्त्रीं मम शत्रुन् मोहय मोहय। ॐ जृम्भिणी स्त्रीं स्त्रीं मम शत्रुन् जृम्भय जृम्भय। ॐ भ्रामिनी स्त्रीं स्त्रीं मम शत्रुन् भ्रामय भ्रामय। ॐ रौद्री स्त्रीं स्त्रीं मम शत्रुन् सन्तापय सन्तापय। ॐ संहारिणी स्त्रीं स्त्रीं मम शत्रुन् संहारय संहारय। ॐ तारिणी स्त्रीं स्त्रीं सर्वपद्भ्य सर्वभूतेभ्यं सर्वत्र रक्ष रक्ष मां स्वाहा। या इमां धारयेद्विद्यां त्रिसन्ध्यं वापि यः पठेत् स दुःखं दूरतस्त्यक्त्वा ह्यन्याच्छत्रुन्न संशयः। रणे राजकुले दुर्गे महाभये विपत्तिषु विद्या प्रत्यङ्गिरा ह्येषा सर्वतो रक्षयेन्नरम्। अनया विद्यया रक्षां कृत्वा यस्तु पठेत्सुधी मन्त्राक्षरमपि ध्यायन् चिन्तयेत् नीलसरस्वती। अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः। ॐ ह्रीं उग्रतारायै नीलसरस्वत्यै नमः। इमं स्तवं धीयानो नित्यं धारयेन्नरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयात्। न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयात्। ॐ प्रत्यङ्गिरायै नमः। ईश्वर उवाच। ॐ ताराया स्तम्भिनी देवी मोहिनी क्षोभिनी तथा हस्तिनी भ्रामिनी रौद्री संहारण्यापि तारिणी। शक्तयो हष्टौ क्रमा देवता शत्रुपक्षे नियोजिता धारिता साधकेन्द्रेण सर्वशत्रुनिवारिणी। ॐ स्तम्भिनी स्त्रीं स्त्रीं मम शत्रुन् स्तम्भय स्तम्भय। ॐ क्षोभिनी स्त्रीं स्त्रीं मम शत्रुन् क्षोभय क्षोभय। ॐ मोहिनी स्त्रीं स्त्रीं मम शत्रुन् मोहय मोहय। ॐ जृम्भिणी स्त्रीं स्त्रीं मम शत्रुन् जृम्भय जृम्भय। ॐ भ्रामिनी स्त्रीं स्त्रीं मम शत्रुन् भ्रामय भ्रामय। ॐ रौद्री स्त्रीं स्त्रीं मम शत्रुन् सन्तापय सन्तापय। ॐ संहारिणी स्त्रीं स्त्रीं मम शत्रुन् संहारय संहारय। ॐ तारिणी स्त्रीं स्त्रीं सर्वपद्भ्य सर्वभूतेभ्यं सर्वत्र रक्ष रक्ष मां स्वाहा। या इमां धारयेद्विद्यां त्रिसन्ध्यं वापि यः पठेत् स दुःखं दूरतस्त्यक्त्वा ह्यन्याच्छत्रुन्न संशयः। रणे राजकुले दुर्गे महाभये विपत्तिषु विद्या प्रत्यङ्गिरा ह्येषा सर्वतो रक्षयेन्नरम्। अनया विद्यया रक्षां कृत्वा यस्तु पठेत्सुधी मन्त्राक्षरमपि ध्यायन् चिन्तयेत् नीलसरस्वती। अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः। ॐ ह्रीं उग्रतारायै नीलसरस्वत्यै नमः। इमं स्तवं धीयानो नित्यं धारयेन्नरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयात्। न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयात्। इति रुद्रयामले श्रीमदुग्रताराय प्रत्यङ्गिरास्तवं। प्रत्यङ्गिराकवचं समाप्तम्।